अर्पिता शीतले तज्जगदात्रि शीतलायै नमो नमः पुष्पदेवादिवन्दनं सर्वे आवाहित देवी देवताभ्यो नमः मन्त्रपुष्पाञ्जलिः ॐ तेनेन जनमय जन्तदेवस्तानि धर्माणि प्रथमान्यासन्नाते हरा तम महिमानः सचन्तत्र पूर्वे साध्याः शान्तिदेवः हरिः ओम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् हरिः ओम् कात्यायन्यै च विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गा प्रचोदयात् हरिः ओम् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः